ओम श्री परमात्मने नमः। अतः सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुन उवाच, ये शास्त्रविधमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषामिष्टा तु का कृष्ण सत्त्वमापो रजस्तमः। श्री भगवान उवाच, त्रिविधा भवति श्रद्धा देहिनां शास्त्रभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यत्श्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः श्वेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं धप्यन्त्येदवो जनाः दम्भाहङ्कारसंयुक्ताः कामरागफलान्विताः कर्षयन्तः शरीरस्थं भूतक्राममचेतसः मां चैवान्तशरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वभिः सर्वस्य रस्त्वभिः सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदा दानं देशाभेदमिमं शृणु। आयुः सप्तबलारोग्यसुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्याः आकारा सात्विकप्रियाः कट्वं ललवनातीक्ष्णतीक्ष्णरुक्षविदायिनः आहाराराजसस्येष्टाः दुःखाक्षोभचोखामयप्रदाः यादयामङ्गदरसं भूदिपर्युषितञ्जयत् उच्छिष्टमभिचामेध्यं भोजनं तामसप्रियम् अपलाकाङ्क्षिभिर्यज्ञः विधितृष्ठो युज्यते यष्टव्यमेवेदि मनः समाधाय स सात्विकः अभिचन्धाय तु फलं भार्तमभि चैवयत् इच्छते परदश्रेष्ठ तैयज्ञ विद्धि राजसं विधिहीनमसृष्टान्नं मन्द्रहीनमदक्षिणं श्रद्धाविरहितैर्यज्ञं तामसं परिसक्षते देवद्विजगुरुप्राज्ञपूजनं शौचमाजवं ब्रह्मचर्यमहिंसा च शारीरं तव उच्यते अनुद्वेगकरौ वाक्यं सत्यं प्रियहितं जयत् स्वाध्यायाप्यसनं चैव वाङ्मयं तव उच्यते मनःप्रसादसौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तद्विरिधन्नरैः अफलाकाङ्क्षिभिर्युक्तैः चात्विकं परिचक्षते सत्कारमानपूजार्थं प्रबोधम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं मूढग्रहाहेनात्मनो यत्
क्रिया क्रियते तपः परस्योत्साधनार्थं वा तत्तामसमुदाहृतम् दातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश यज्ञाश विहिता पुरा तस्माद्धूमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिना तदित्यनभिसन्धाय फलैर्यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चत्तः पार्थ युज्यते यज्ञे तपसि दाने च स्थिति सदिति सोच्यते कर्म चैव तदर्भीयम् सदित्येवाभिधीयते अश्रद्धयाहुदन् दत्तम् तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य प्रेत्य नो हिह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः।